ॐ गुरुभ्यो नमः श्रीमद्भगवद्गीता पदमूडवाध्यायं क्षेत्रक्षेत्रज्ञविभागयोगं श्लोकम् इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च जन्ममृत्युजरा व्याधिदुःखदोषानुदर्शनम् ఇంద్రియార్ధముల యందు వైరాగ్యము అహంకారము లేకుండుట పుట్టుక ముసలితనము రోగములు చావు వంటి వాటి వలన కలుగు దుఃఖము దోషమును మాటిమాటికి స్మరించుట इन्द्रियार्थेषु इन्द्रियार्थेषु वैराग्यं वैराग्यम् इन्द्रियार्थेषु वैराग्यम् इन्द्रियार्थेषु वैराग्यम् अनहङ्कार अनहङ्कार एव च एव च अनहङ्कार एव च अनहङ्कार एव च इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च जन्म मृत्युजरा व्याधि जन्म मृत्युजरा व्याधि जन्म मृत्युजरा व्याधि जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् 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 जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् जन्म मृत्युजरा व्याधिदुःखदोषानुदर्शनम् इन्द्रियार्थेषु इन्द्रियार्थेषु वैराग्यम् वैराग्यम् इन्द्रियार्थेषु वैराग्यम् इन्द्रियार्थेषु वैराग्यम् अनहङ्कार अनहङ्कार एव च एव च अनहङ्कार एव च अनहङ्कार एव च इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च जन्म मृत्युजरा व्याधिः जन्म जन्ममृत्युजराव्याधि जन्ममृत्युजराव्याधि जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् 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 जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यम् इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च अनहङ्कार एव च जन्म मृत्युजरा जन्म मृत्युजरा दुःखदोषानुदर्शनम् दुःखदोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यम् इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च अनहङ्कार एव च जन्म मृत्युजरा जन्म मृत्युजरा दुःखदोषानुदर्शनम् दुःखदोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्ममृत्युजरा व्याधि दुःखदोषानुदर्शनम् जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा दुःखदोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा दुःखदोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्ममृत्युजरा व्याधि दुःखदोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च जन्म मृत्युजरा व्याधिदुःखदोषानुदर्शनम् जन्म मृत्युजरा व्याधिदुःखदोषानुदर्शनम् <tIS> इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् जन्म मृत्युजरा व्याधिदुःखदोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च जन्म मृत्युजरा व्याधिदुःखदोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च जन्म मृत्युजरा व्याधिदुःखदोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यमनहंकार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यमनहंकार एव च जन्म इन्द्रियार्थेषु वैराग्यमनहंकार एव च जन्म मृत्युजरा व्याधिदुःखदोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च जन्म मृत्युजरा व्याधिदुःखदोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च जन्म मृत्युजरा व्याधिदुःखदोषानुदर्शनम् इन्द्रियार्थेषु वैराग्य मनहङ्कार एव चुजरा इन्द्रियार्थेषु वैराग्य मनहङ्कार एव च जन्म मृत्युजरा व्याधिदुःखदोषानुदर्शनम् सर्वं श्रीकृष्णार्पणमस्तु